लक्ष्मी नित्यपुरुषाम् अधिपञ्च निजम् वसुदां वसुधारिणी नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपराम् बुद्धिम् अनगाम् हरिवल्लभाम् अशोकामृताम् तीर्थाम् लोकशोकविनाशिनि नमामि धर्मनिलयां करुणां लोकमातरम्

करिष्यते विमलाम् विश्वजननि दुष्टिं दारिद्रनासिनी प्रीतिपुष्करिणी चांतां शुभ्रमान्यां परम्जीम भास्करिम् बिल्वरेयाम् मलारोहाम् यशस्विनी वसुंधरा मुलाङ्गं हरिणीं मे मम हरिं दनञ्ञं करिष्यति श्रेयसौम्यां सुवप्रदा शुभहेस्यगतानं च वरलक्ष श्रीनारायण समासितां कारिद्रंसिनीं देवे सर्वोपद्रववाहि नवदुर्गा महाकाले ब्रह्मविष्णशिवात्कां त्रिकाल नमामि भुवनेश्वरी लक्ष्मीं क्षीरसमुद्रराजतलैकां श्रीरं कदामेश्वरी दासीभूत समस्त शब्द विभवेदंगाधर कुटिबिनी सर शिमला मुकुंद क्रिया कमल कमलाय का श्री श्री विष्णु कमल वासी विश्व श्रीदे कमल कोई प्रसिद सतम नमता शरण